अथ पञ्चमोऽध्यायः। मेषराशेः अश्विनी नक्षत्रस्य तृतीयचरणम्। ईश्वर उवाच अथातः सम्प्रवक्ष्यामि नक्षत्रतुरगस्य तु तृतीयस्य ततो देवी प्रायश्चित्तमतः शृणु। अयोध्या पुरतो देवी दक्षिणे पूर्वदिग्गते नारायणपुरे रम्ये राजपुत्रो भवत्तदा स्वकर्मनिरतो दान्तः प्रजापोषणतत्परः नाम तश्चोलसिंहेति तस्य पत्नी प्रभावती तस्य मित्रं द्विजोऽप्येकः स्वकर्म परिवर्जितः एकदा मृगयां यातो राजपुत्रस्य ब्राह्मणः मृगं हत्वा वरारोहे जग्मतुर्गहने वने मांसस्य देवी भागार्थं कलहो हि महानभूत् ततः स ब्राह्मणो दुष्टः क्रोधेनैवापि च द्विषन् मरणं तस्य भो देवी बभूव गहने वने ततश्चिन्तापरीतात्मा राजपुत्रो गृहं ययौ गृहे चकारयामास तस्य कर्म यथाविधि ततो बहुगते काले प्रयागे मकरे मुदा शरीरं त्यक्तवान् देवी भार्यया सहितस्तदा स्वर्गं भुक्त्वा युगान् सप्त ततः पुण्यक्षये सति मर्त्यलोके भवेत् जन्म धनधान्यसमन्वितः भार्यया सहितो देवी मध्यदेशे वरानने पुत्रो न जायते देवी पूर्वकर्म विपाकतः ब्रह्महत्या फलेनैव मृतवत्सोऽपि वा भवेत् तस्य शुद्धिं प्रवक्ष्यामि यतः पुत्रः प्रजायते तदुद्देशेन कर्तव्यः तडागो वापि कापथि हरिवंशश्रवणं देवी विधिपूर्वमथ शिवे दशवर्णाः प्रदातव्याः स्वर्णयुक्ता सहाम्बराः एवं कृतेन सन्देहो वंशस्तस्य प्रजायते सा स्त्री स्यात् सुखिनी देवी सत्यमेव न संशयः काकवन्द्यत्समुक्ता स्यात् मृतवत्सा सुखावहा व्याधिनाशो भवे देवी नात्र कार्या विचारणा इति पञ्चमोऽध्यायः।